Om Gam Ganapatiye Namaha. Om Namo Jai Sri Rama. The slokas from Lord Sri Rama Pattabhishekam are very effective to achieve a job or to solve job or any issues for that matter. This is like a Sanjeevani mantram. Hence, let us try to learn the slokas from Lord Sri Rama Pattabhishekam today from 61 till 65 and learn them. The text of these slokas are given in the description below. अभ्यसिञ्च नरव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा ऋत्विग्भिर्ब्राह्मणैः पूर्वं कन्याभिर्मन्त्रिभिस्तथा योधैश्चैवाभ्यषिञ्चंस्ते सम्प्रहृष्टासनैगमैः सर्वौषधिरसैर्दिव्यैर्देवतैर्नभसि स्थितैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः ब्रह्मणा निर्मितं पूर्वं किरीटं रत्नशोभितम् अभिषिक्तः पुरायेन मनुस्तं दीप्ततेजसं तस्यान्ववाये राजानः क्रमाद्येनाभिषेचिताः सभायां हेमक्लुप्तायां शोभितायां महाजनैः. ओम नमो जय श्रीराम.